अयि भोज बालाः, किं भवन्तः जानन्ति ईश्वरः कुत्र अस्ति? मान्ये, ईश्वरः देवालये भवति। वत्साः, ईश्वरः न केवलं देवालये, अपि तु सर्वत्र व्याप्तः अस्ति। तत् कथम् आचार्ये? किम् ईशावास्यमिदं सर्वम् इति न श्रुतवन्तः? नैव आर्ये, तस्य कः अर्थः? एतत् सर्वं जगत् ईशेन व्याप्तः अस्ति, ईश्वरः सर्वत्र अस्ति इति अर्थः। मान्ये, ईश्वरः वृक्षे, कक्षायां, शिलायां, क्रीडाङ्गणे चापि अस्ति किम्? आम्, ईश्वरः सर्वत्र अस्ति। पुरा कश्चन भवादृशः अल्पवयस्कः बालः ईश्वरः सर्वत्र अस्ति इति दर्शितवान्। इदानीं तमेव प्रसङ्गं पठामः। अनन्तरम् अभिनयसहितं नाटकमपि करिष्यामः।